ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु छयद्विधिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे सर्वादौ वयं सूत्रं पठितवन्तः आत्मन् विश्वजनभोगोत्तरपदात् खः इति। तत्र आत्मन् इति शब्दात् विश्वजन इति शब्दात् भोगोत्तरपदाच्च शब्दात् तत्र ख इति प्रत्ययः भवति इति अर्थः दृष्टः। तत्रैव क्रमशः उदाहरणानि अपि अस्माभिः साधितानि। तत्र आत्मनेः हितम् आत्मनीनं विश्वजनेभ्यः हितं विश्वजनीनम् इति पठितं। तत्र सिद्धान्तः अपि ज्ञातः, भाष्यादिषु उक्तः कर्मधारया देवेष्यते इति। कर्मधारयस्थात् समस्तपदादेव अयं विश्वजन इति समस्तपदादेव अयं खप्रत्ययः इष्यते। षष्ठीतत्पुरुषात् बहुव्रीहेश्च छप्रत्ययः एव भवति। अतः तत्र तु विश्वजनीयम् इति एव रूपं भवति इत्यर्थः। ततः पञ्चजनादुपसङ्ख्यानम् इति वार्तिकं पठितं। नाम पञ्चजन इति शब्दादपि तत्र खप्रत्ययः वक्तव्यः तस्मै हितम् इत्यस्मिन् अर्थे। पञ्चजनेभ्यः हितं पञ्चजनाय वा हितं यदि समाहारः तर्हि पञ्चजनीनम् इत्युच्यते। अत्र अग्रे सर्वजनात् ठैङ्खश्च इति वार्तिकान्तरं पठितं। तत्र सर्वजन इति शब्दात् ठञ् प्रत्ययोऽपि भवति, खप् प्रत्ययोऽपि भवति तस्य अर्थः। अतः सार्वजनिकः सर्वजनीनः इति रूपद्वयं तत्र अस्माभिः साधितं। तदनन्तरं महाजनात् ठञ् इति अग्रिमं वार्तिकं पठितं। महाजन इत्यस्मात् शब्दात् ठञ् प्रत्ययः तस्मै हितम् इत्यस्मिन् अर्थे भवति। अतः महाजनिकः इति उदाहरणं तत्र अस्माभिः साधितम्। एतावन्ति उदाहरणानि उक्त्वा तदनन्तरं भोगोत्तरपदात् खप्रत्ययस्य उदाहरणं मातृभोगिनः, पितृभोगिनः, राजभोगिनः, आचार्यभोगिनः इति इमानि उदाहरणानि दृष्टानि। तत्र गणसूत्रम् एकं पठितं। गतपाठे मया कदाचित् वार्तिकत्वेनैव अस्य व्यवहारः कृतः। अतः सः मम प्रमादः तत्र क्षन्तव्यः। गणसूत्रमिदं न तु वार्तिकम्। अतः एतेन वार्तिकेन आचार्यशब्दात् परतः भोगीन इति खप्रत्ययान्तः शब्दः यदा भवति तदा णत्वस्य निषेधः उच्यते। णत्वस्य अट्कुपाङ्नुं व्यवायेपि इत्यनेन सूत्रेण अप्रवृत्तावपि अयं निषेधः सिद्धान्तम् एतं ज्ञापयति यत् प्रकृते अट्कुपाङ्नुं व्यवायेपि इत्यनेन भोगीन इति शब्दे परतः पूर्वपदस्थात् निमित्तात् भोगीन इति शब्दे परतः नकारस्य णत्वं भवति, परन्तु आचार्यभोगीन इति शब्दं विहाय अस्मिन् समस्ते शब्दे अथवा अस्मिन् समस्तपदे तत् णत्वं न भवति।
एतद्विहाय मातृभोगीण पितृभोगीण इत्यादिषु तु णत्वं भवत्येव इति अयं सिद्धान्तः अस्माभिः तत्र पठितः गतपाठे इति एतावान् विषयः गतपाठे अस्माभिः तत्र पठितः। नैव सर्वपुरुषाभ्यां णढयं इति अन्यदपि सूत्रं तत्र अस्माभिः आरब्धं वर्तते। सूत्रमारब्धम् अस्य सूत्रस्य एकम् उदाहरणमपि दृष्टं। सर्वस्मै हितं सार्वं सर्वीयं, तत्र वार्तिकमपि एकं पठितं। किं सर्वाण्णो वेति वक्तव्यं नाम सर्व इति शब्दात् णप्रत्ययः विकल्पेन वक्तव्यः इति तस्य अर्थः अस्माभिः दृष्टः। समीचीनम्। ततः सर्वस्मै हितं सार्वं सर्वीयं न अणप्रत्यये पक्षे सार्वम् इति रूपं साधितं पक्षे औत्सर्गिकः च प्रत्ययः प्रवृत्तः सर्वीयम् इति च रूपं साधितम्। तदनन्तरं वार्तिकम् अस्माभिः आरब्धं पुरुषाद्वधविकारसमूहतेन कृतेष्विति वाच्यमित्यपि दृश्यते, परन्तु समानः एव विषयः। नाम सूत्रे नाम सर्वपुरुषाभ्याम् इत्यादि सूत्रे पुरुषशब्दः तत्र तस्मै हितम् इत्यस्मिन्नर्थे ढञ् प्रत्ययं न प्राप्नोति, परन्तु केचन अन्ये भिन्नाः अर्थाः परिगणिताः वर्तन्ते, येषु अर्थेषु पुरुषशब्दात् ढञ् इति प्रत्ययः भवति इति। ते के अर्थाः ते चेत् अस्मिन् वार्तिके उक्ताः वर्तन्ते। समीचीनम्। तस्य वार्तिकस्य अर्थः च तत्र ग्रन्थकारेण उक्तः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिषु अस्य वार्तिकस्य अर्थः अपि अस्माभिः दृष्टः। तत्र पुनः पठ्यते, ताः पङ्क्तयः मया पठ्यन्ते। पुष्पशब्दात् वधादिषु अर्थेषु ढञ् स्यात् न हितार्थे इत्यर्थः। पुरुषशब्दात् एते ये अर्थाः परिगणिताः सन्ति उपरि, विकारार्थः, समूहार्थः, तेन कृतम् इति च अर्थः, अस्मिन् अर्थे एव ढञ् प्रत्ययः भवति। तत्र तस्मै हितम् इत्यस्मिन् अर्थे तु न भवति। अग्रे उच्यते ननु तत्र कश्चन पक्षः अपि अस्माभिः आरब्धः आसीत्। ननु तेन कृतम् इति समुदायस्य असुबन्तत्वात् कथं समासे निवेशः इत्यतः नाम पूर्वपक्षः, समस्या अस्माभिः उपस्थापिता आसीत् गतपाठे। यतः तत्र वार्तिके तेन इति सुबन्तं कृतम् इति च भिन्नं पृथक् सुबन्तं, तयोः सङ्घातः नाम समूहः, द्वयोः पदयोः समूहः अस्मिन् वार्तिके श्रूयमाणः वर्तते। कथमेवं प्रयोक्तुं शक्यते? परिनिष्ठितानि पदानि समस्ते पदे कथं वा अस्माभिः सुब्लोपं विना प्रयोक्तुं शक्यन्ते वा न वा? तेन इति प्रयोक्तव्यमेव यदि तस्य मूलशब्दः समासे प्रयुक्तः भविष्यति, टाप् प्रत्ययः न प्रयुक्तः भविष्यति, तद् इति वा प्रयोक्तव्यं। तत्र कृतम् इत्यस्य तु कृत इति शब्दः एव यद्यपि अस्ति, तस्य समग्रशब्द बहुवचनत्वात् कृतेषु इति श्रूयते अन्ते, एवं खलु? अतः तत्र कथं वा एवं रीत्या तेन कृतमिति निष्पन्नपदयुक्तं
निष्पन्नपदयुक्तः एषः सङ्घातः, एषः समुदायः समस्तपदे प्रयुक्तः। सङ्गतिर्न भवति खलु। कथं वा साधनीयं, केन सूत्रेण साधनीयम्, अथवा का तत्र व्याकरणव्यवस्था इत्युच्यते। एवं खलु। इति पक्षः उपस्थापितः। अस्य पक्षस्य समाधानं, पूर्वपक्षस्य समाधानम् उत्तरपक्षत्वेन अद्य अस्माभिः अत्र प्रदास्यते। समीचीनं। तत्र आम्, एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च तत्र तृतीयः पाठः छयद्विधिप्रकरणस्य सम्पन्नः। अधुना तावत् चतुर्थः पाठः छयद्विधिप्रकरणस्य अस्य आरब्धः भवति। सः च अस्माभिः अग्रिमपङ्क्त्या आरभ्यते। भाष्ये तत्र व्याख्याता कथयति भाष्येति। मूले पश्यन्तु। भाष्यप्रयोगसामर्थ्यात् तेन इत्यस्य द्वन्द्वमध्ये निवेशः इति। एवं खलु। तेन इति नाम तृतीयाविभक्तियुक्तं यत् पदं वर्तते, तस्य तृतीयाविभक्तियुक्तस्य प्रकृते द्वन्द्वे निवेशः मन्यते। द्वन्द्वे निवेशः क्रियते। यद्यपि तत्र द्वन्द्वसमासे तृतीयान्तपदस्य अस्य प्रवेशः अयुक्तः, नाम तत्र अलुक् इत्यादिकं किमपि न भाति। अलुक् विधानं तत्र नाम तेन, तद् इति शब्दात् टा प्रत्ययान्तः तेन इति यत् टा इति तृतीयाविभक्तेः एकवचनान्तं यत् पदं निर्मितं वर्तते तेन, तत्र तृतीयायाः अलुकि सत्येव तस्य तत्र निष्पन्नस्य पदस्य नाम तृतीयाविभक्ति एकवचनसहितस्य समासे अन्तर्भावः भवतु इति अत्र कश्चन नियमोऽपि नास्ति, नाम सूत्रादिकमपि किमपि नास्ति। तथापि भाष्यकारेण स्पष्टतायै अत्र मध्ये तृतीयान्तं तेन इति निवेशितं, तेन कृतम् इति अर्थकथनाय तस्य नाम सुबन्तस्यापि सङ्घातं समुदायं कृत्वा तत्र अस्मिन् द्वन्द्वे प्रयोगः कृतः। अतः भाष्यप्रयोगसामर्थ्यात् भाष्यकारेण अयं प्रयोगः कृतः वर्तते। अतः भाष्ये प्रयोगसामर्थ्यात् अस्मिन् स्थले अस्माभिः असाधुत्वं वक्तुं नैव शक्यते। यद्यपि सूत्रदृष्ट्या अस्य सिद्धिः न स्यात्, तत्पूर्वमपि उक्तं, परन्तु ऋषिप्रयोगसामर्थ्यात् अस्य साधुत्वं यथावत् स्वीक्रियते तावदेव। यतोहि ऋषिः अथवा महर्षिः पतञ्जलिः अस्माकं कृते शिष्टः। अतः समीचीनम्। ततः अग्रे कथयन्नस्ति व्याख्याता। किं कथयति? अणिप्राप्ते इति। अस्तु, तत्पश्चात् पश्यामः। आदौ रूपसिद्धिः क्रमः यः आरब्धः वर्तते मूले तम् अनुसरामः। किं कथयति पश्यन्तु। पुरुषस्य वधः पौरुषेयः। पश्यन्तु, एवं खलु। पुरुषस्य हननम् अपि पौरुषेयः भवति। अत्र वधार्थे पुरुष इत्यस्मात् शब्दात् सर्वपुरुषाभ्यां णढञ् इत्यनेन सूत्रेण ढप्रत्ययः भवति। पुरुष ढञ्, पुरुष ढ, पुरुष एय, अकारलोपः, पुरुष एय, नैव आदौ आदिवृद्धिः, पौरुष एय, तदनन्तरं
षकारोत्तरवर्ती यः अकारः तस्य लोपः विधीयते। पौरुषेय इति रूपं तत्र सिद्धं भवति। सम्यक्। समीचीनम्। ततः तत्र अग्रे गच्छामः। किं कथयति मूले तस्येदम् इत्यणि प्राप्ते। पुरुषस्य वधः अत्र तस्येदम् इत्यनेन निर्वाहः भवति खलु, वा न वा? कथयति इति अणि प्राप्ते। कथयति अनेन ढञ् शेषः, नाम इति तत्र योजनीयं। किम् अनेन ढञ् अर्थात् इत्यणि प्राप्ते अनेन, अनेन केन? पुरुषाभ्यां नढञौ इत्यनेन, अपि च पुरुषाद् वधविकारसमूहतेन कृतेषु इत्यनेन च वार्तिकेन तत्र पुरुषस्य वधः इत्यस्मिन् अर्थे ढञ् प्रत्ययः भवति इति। नाम अणं प्रबाध्य अयं ढञ् अत्र प्रवर्तते, अन्यथा तस्येदम् इत्यनेन एव अर्थनिर्वाहे जाते अत्र अणप्रत्ययः स्यात्। अतः ढञः क्षन्तव्यः, अणः अपवादः प्रकृतस्थले अयं ढञ् भवति इति भावः। सम्यक्। ततः कथयति, आम् मूले पश्यन्तु, पुरुषस्य विकारः पौरुषेयः। रूपं सर्वत्र समानमेव, अर्थः परिवर्तः भवति तावदेव। इदानीं वधार्थे अस्माभिः रूपं पौरुषेयम् इति रूपं दृष्टं खलु। पुरुषस्य विकारः नैव, ततः पूर्वं पुरुषस्य वधः पौरुषेयः इति रूपं दृष्टं, वा न वा? इदानीम् अग्रे पुरुषस्य विकारः पौरुषेयः, तर्हि तत्र व्याख्याता इङ्गितं करोति प्राणीति। मूले पश्यन्तु, प्राणिरजतादिभ्यो इति ऐ प्राप्ते, एवं खलु कथयति। रजतादित्वाद् ऐ प्राप्ते, नाम रजतादिगणे पठितः भवति अयं शब्दः इति कृत्वा अत्र ऐ प्राप्तः भवति, एवं खलु। प्राणिरजतादिभ्यो इति ऐ प्राप्ते, व्याख्याता कथयति रजतादित्वात् ऐ प्राप्ते अनेन ढञ् इत्यर्थः। नाम ऐ अत्र प्राप्तः भवति, परन्तु अनेन सूत्रेण ढञ् प्रत्ययः एव भवति। अतः पुरुष ढञ्, पुरुष एय आदिवृद्धि, पौरुष एय षकारोत्तरवर्ती यः अकारः तस्य लोपः भवति, पौरुषेय इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अग्रे उच्यते समूहेऽपि अणि प्राप्ते इति। मूले पश्यन्तु, समूहेऽपि अणि प्राप्ते, वार्तिके अस्माभिः वधार्थे उदाहरणं साधितं, विकारार्थे उदाहरणं साधितम्। इदानीं समूहार्थे चिन्तनं क्रियमाणं वर्तते। कथयति समूहेऽपि अणि प्राप्ते, कथयति तत्र व्याख्याता, तस्य पुरुषाणां समूहः इत्यस्मिन् अर्थे तस्य समूहः इत्यणि प्राप्ते, नाम इत्यनेन अणः प्राप्तौ सत्याम् अनेन ढञ् इत्यर्थः। नाम अनेन सूत्रेण ढञ् प्रत्ययः भवति। तस्य समूहः इत्यनेन अणप्राप्तः आसीत्, परन्तु प्रकृतसूत्रेण एषु अर्थेषु, नाम अस्मिन् अर्थे, नाम समूहार्थे ढञ् प्रत्ययः एव भवति। अतः पुरुषाणां समूहः अपि पौरुषेयः इत्येव भवति इति अवगन्तव्यं। सम्यक्। वा न वा? ततः अग्रे गच्छामः। पुरुषाणां वा पुरुषस्य वा समूहः, पुरुषाणाम् इत्येव वक्तुम् उचितं। समीचीनं। मूले अपि इदमेव उक्तं, नाम समूहेऽपि अणि प्राप्ते। समीचीनम्। अग्रे तत्र केचन विचाराः सन्ति उच्यमानाः।
पौरुषेयवृत्ता इवेति इति तस्य अर्थं कथयति। आदौ मूलपङ्क्तिं दृष्ट्वा आगच्छामः। पश्यन्तु किं कथयति। समूहे नैव एकाकिनोऽपि परितः पौरुषेयवृता इव इति माघः प्रयोगं दर्शयन् अस्ति। पौरुषेयवृता इत्यस्य नाम तत्र समूहार्थे पौरुषेयः इति प्रयोगः यः कृतः वर्तते माघेन, तं प्रयोगं पुरस्कृत्य तत्र उदाहरणं प्रस्तुवन् वर्तते ग्रन्थकारः। साक्षात् काव्यस्य उदाहरणमेव आदाय प्रस्तुवन् वर्तते। समीचीनं। तत्र पश्यन्तु, पौरुषेयवृता इव इति। पौरुषेयवृता इत्यत्र अस्ति विचारः। पुरुषसमूहवृता इत्यर्थः। तत्र पौरुषेय इत्यनेन शब्देन समूहार्थः स्वीकृतः वर्तते। अतः तस्मिन् समूहार्थे पौरुषेय इति प्रयोगः एवं सिद्ध्यति यथा अत्र साध्यमानं वर्तते। सम्यक्। कथयति परितः आदर्शप्रतिफलनादिति भावः। एवं खलु। पुरुषस्य समूहः पौरुषेयः इत्युच्यते। अत्र पुरुषाणां समूहः इति न विवक्षितं, पुरुषस्य समूहः इति विवक्षितं। नाम कश्चन पुरुषः वर्तते, तं परितः कश्चन समूहः वर्तते, सः समूहः पौरुषेयः वर्तते। कुतः? तदेव तस्य समूहः इत्यस्मिन् अर्थे। कथयति आदर्शप्रतिफलनादिति भावः। नाम एषः यः जनः वर्तते, तं जनं परितः, तं जनं सर्वेपि आदर्शत्वेन पश्यन्तः सन्ति। एषः विशिष्टः जनः वर्तते, कश्चन पूज्यस्थानीयः जनः वर्तते। अतः तत्र तस्य जनः नाम पुरुषः, तस्य पुरुषस्य समूहः पौरुषेयः इति उच्यते इति अभिप्रायः व्याख्यातुः। एवं खलु। काव्यस्य यदुदाहरणं दत्तं तत्रापि अयमेव तत्र अभिप्रायः भवति। विशेषेण तु काव्ये तत्स्थलम् उद्घाट्य सम्बन्धपूर्वकम् अस्माभिः चिन्तनीयं भवति। समीचीनम्। तर्हि तत्र उक्तं तदेव पुरुषसमूहवृता इव इत्यर्थः। न वाक्ये यद् उक्तं नाम काव्यस्य समूहे काव्यस्य वाक्यं यद् उदाहृतं तत्र पुरुषशब्दात् यः समूहार्थः नाम पौरुषेयशब्दात् यः पुरुषसमूहार्थः यः गम्यमानः वर्तते सः अत्र प्रतिपाद्यमानः वर्तते इति भावः। परितः आदर्शफलनादिति भावः इति तु उक्तमेव। नाम समूहः यत्र वर्तते तत्र कस्यचित् कञ्चन जनं परितः तत्र जनस्य लोकविशेषस्य उपस्थितिः वर्तते, अर्थात् समूहः वर्तते इति अर्थः तत्र गम्यमानः वर्तते काव्यप्रयोगे। अतः काव्यप्रयोगमपि दृष्ट्वा वयम् अत्र निर्णेतुं शक्नुमः यत् अथवा द्रष्टुं शक्नुमः यत् पौरुषेय इति प्रयोगः तत्र पुरुषस्य समूहः इत्यस्मिन् अर्थे अपि व्यवह्रियते इति भावः। इति त्रिषु अर्थेषु अस्माभिः अत्र व्यवस्था उदाहरणानि दृष्टानि। उदाहरणं सर्वत्र एकमेव, पौरुषेय इत्येव, परन्तु तत्र अर्थभेदः अस्ति। वधार्थः तस्य तदेव पुरुषाद् वधविकारसमूहतेन कृतेषु अथवा वधार्थे पौरुषेयशब्दः साधितः, विकारार्थे पौरुषेयशब्दः साधितः, समूहार्थेऽपि पौरुषेयशब्दः साधितः। अधुना तेन कृतम् इत्यस्मिन् अर्थे पौरुषेयशब्दसिद्धिः कर्तव्या वर्तते इति। समीचीनं। तर्हि तत्र अग्रे उदाहरणं व्याख्याता कथयति तेन कृत इति। मूले पश्यन्तु, तेन कृते ग्रन्थे अणिप्राप्ते, अग्रन्थे तु प्रासादादौ अप्राप्ते एव इति विवेकः इति। अस्य व्याख्यानं पठामः। पुरुषेण कृतः ग्रन्थः
इत्यर्थे नाम अस्मिन् अर्थे कृते ग्रन्थे इत्यणि प्राप्ते अधिकृत्य कृते ग्रन्थे इत्यनेन सूत्रेण तत्र अणप्रत्ययः प्राप्तः भवति। एवं खलु? कथयति पुरुषेण कृतः प्रासादः इत्यर्थे तु कस्मिन्नपि प्रत्यये अप्राप्ते अनेन ढञ्त्यर्थः। मूले पश्यन्तु आदौ पङ्क्ते तेन कृते ग्रन्थे अणि प्राप्ते तेन कृते अधिकृत्य कृते ग्रन्थे अथवा तेन कृतम् इत्येव वा इति नैव अधिकृत्य कृते ग्रन्थे इत्यनेन अणः प्राप्तिः भवति। अणि प्राप्ते अग्रन्थे तु प्रासादादौ नाम ग्रन्थः यः नाम तेन कृतम् इत्यस्मिन् अर्थे ग्रन्थः न अथवा तेन कृतः कः अथवा तेन कृतम् इत्येव वक्तव्यं। तेन कृतम् इत्यस्मिन् अर्थे ग्रन्थः यदि न विवक्षितः भवति प्रासादादिः अन्यः कश्चन विवक्षितः भवति तत्र अप्राप्ते एव न अप्राप्ते एव अत्र ढञ् आरभ्यते इति विवेकः। नाम एवं रीत्या अत्र ज्ञातव्यं सम्यक्। तदेव व्याख्यात्रापि तदेव उक्तं। पुनः पश्यन्तु पुरुषेण कृतः ग्रन्थः इत्यर्थे कृते ग्रन्थे इत्यणि प्राप्ते खलु तेन कृते ग्रन्थे पुरुषेण कृतः प्रासादः इत्यर्थे तु कस्मिन्नपि प्रत्यये अप्राप्ते अनेन ढञि इत्यर्थः। नाम अनेन ढञि प्रत्ययः भवति। अर्थात् प्राप्ता प्राप्त व्यवस्था एषा वर्तते। उभयत्र व्यवस्था इति वा एषा वक्तुं शक्यते इति भावः। समीचीनम् इति तत्र एतावान् विशेषः एतत् सूत्रगतः भवति। सम्यक्। सर्वत्र प्रयोगः एक एव ढञ् प्रत्ययान्तः तत्र पौरुषेयः इत्येव प्रयोगः। परन्तु पुरुषस्य वधः अपि पौरुषेयः भवति, पुरुषस्य विकारोपि पौरुषेयः भवति, पुरुषस्य समूहोपि पौरुषेयः भवति। पुरुषेण यत् कृतं भवति अथवा यः कृतः भवति सोऽपि तत्र पौरुषेय एव भवति इति अस्य अर्थः भवति। सम्यक्। अस्तु, एतत् सूत्रगतः विषयः सम्पन्नतां गतः। इदानीं वयम् अग्रिमं सूत्रं तत्र प्रविशामः। तच्च भवति एवं माणवचरकाभ्यां खञ् इति। माणवचरकाभ्याम् अत्र पञ्चमी विभक्तिः भवति, द्विवचनं च भवति। पञ्चमी विभक्तेः द्विवचनान्तम् इदं भवति। एवं खलु माणवश्च चरकश्च माणवचरकौ ताभ्यां माणवचरकाभ्याम् इति। ततः खञ् इति प्रथमान्तं विधीयमानं प्रथमान्तं भवति। एवं किल। ततः प्रकृते तस्मै हितम् इत्यनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एतेषां च अत्र अधिकारः वर्तते, अनुवर्तनं वर्तते अधिकारवशात्। एवं खलु। अपि च तदेव औत्सर्गिकः छप् प्रत्ययः यः भवति तस्य अपवादः एषः खञ् प्रत्ययः अत्र वर्तते इति चिन्तनीयम्। समीचीनम्। अनुवृत्त्यादिकं सर्वं दृष्टम्। इदानीं सूत्रार्थः कर्तव्यः वर्तते। तत्र व्याख्याता कथयन्नस्ति। अग्रे पश्यन्तु सूत्रार्थं कथयन्नस्ति। किं कथयति पश्यन्तु। आभ्यां चतुर्थ्यन्ताभ्यां हितम् इत्यर्थे। एवं खलु। नाम आभ्यां नाम काभ्यां माणव इति शब्दात् चरक इति शब्दात् च तत्रापि कीदृशाभ्यां चतुर्थ्यन्ताभ्यां हितम् इत्यस्मिन् अर्थे खञ् स्यादित्यर्थः।
खञ् इति प्रत्ययः भवति इति भावः। वयं जानीमः खञः ञकारः इति संज्ञकः भवति खकारस्य आम् ख यः अवशिष्टः भवति तस्य स्थाने एवं खलु, नाम तत्र आम् तस्य स्थाने ईनादेशः भवति। ख यः वर्तते तस्य स्थाने ईनादेशः खञः ञकारस्य इति संज्ञा भवति। एवं मूले सूत्रार्थः न उक्तः, मूले साक्षात् उदाहरणं प्रस्तुतं, तच्च अस्माभिः साधनीयं वर्तते। व्याख्याता तत्र इङ्गितं कुर्वन् वर्तते माणवीनम् इति। तत्र अग्रे कथयति मनोः कुत्सितम् अपत्यं माणवः इति। समीचीनम्। अपत्ये कुत्सिते मूढे मनोः औत्सर्गिकोणः स्मृतः। नकारस्य च मूर्धन्यः तेन सिद्ध्यति माणवः इति अपत्याधिकारवार्तिकात्। इदं वार्तिकं तु अपत्याधिकारे अस्माभिः प्रायः मूले न पठितं, परन्तु अस्य वार्तिकस्य तत्र अभिप्रायेण उपेतः प्रयोगः माणवः इति अस्माभिः साधितः। भवन्तः स्मरेयुः। किमपि नास्ति अत्र, नाम माणवशब्दः कथं सिद्ध्यति तद्विषये उक्तं नास्ति तावदेव। अग्रे उच्यते माणवाय हितम् इति विग्रहः। एवं खलु, इत्यस्मिन् विग्रहे माणवजरकाभ्यां खञ् इत्यनेन सूत्रेण खञ् प्रत्ययः भवति। माणव खञ् चतुर्थ्यन्तात्। माणव ख तस्य ईनादेशः माणव ईन आ। एवं खलु। तदनन्तरं तत्र यस्य च इत्यनेन वकारोत्तरवर्तिनः तत्र अकारस्य लोपः। माणव ईन माणवीन सुप्रत्ययः तस्य स्थाने अं पूर्वरूपं च विधाय माणवीनम् इति रूपं सिद्धं भवति। तदनन्तरं चारक इति शब्दादपि खञ् प्रत्ययः उक्तः खलु। अतः चरकाय हितं तत्र व्याख्याता कथयति चारकीणमिति तत्र उक्तं। तस्य मूलात् रूपसिद्धिं कथयन् अस्ति। कथयति चरतीति चरः पचाद्यच्, नाम चरधातुः पचादिगणे अन्तर्भाव्यते, ततः अच प्रत्ययः क्रियते, चारा इति रूपं तत्र साध्यते। कथयति ततः स्वार्थिकः कः। एवं खलु, नाम चारा इत्येतस्मात् स्वार्थिकः कः प्रत्ययः चारका इति। एवं खलु। तर्हि चरकाय हितम् इति अस्मिन् विग्रहे चरक इति चतुर्थ्यन्तात् ख प्रत्ययः ईनादेशः अलोपः आदिवृद्धिः चारकीण अट्कुपाङ्गं व्यवायेपि इत्यनेन चारकीण सुप्रत्ययः तस्य स्थाने अं पूर्वरूपादिकं च विधाय चारकीणम् इति। एवं खलु। ततः अस्मिन् सूत्रे एतावानेव विशेषः। ततः अग्रिमं सूत्रम् अत्र उच्यते तदर्थं विकृतेः प्रकृतौ इति। तत्र सूत्रे प्रथमं पदं भवति तदर्थं। प्रथमाविभक्तेः एकवचनान्तं भवति नपुंसकलिङ्गे। तस्मै इदं तदर्थं। ततश्च विकृतेः इति पञ्चम्यन्तं। विकृति इति इकारान्तस्य पञ्चमी विभक्तेः एकवचनान्तं भवति। प्रकृतौ इति प्रकृति इति स्त्रीलिङ्गे विद्यमानस्य शब्दस्य सप्तमी विभक्तेः एकवचनं भवति। तदेव व्याख्याता अपि कथयन् अस्ति अग्रे तदर्थमिति सामान्येन पुंसकं
तस्मै इदं तदर्थं खलु अर्थेन नित्यसमासः विशेषे लिङ्गता च वक्तव्या इति तत्र पठितं खलु पूर्वम् अस्माभिः समासेषु चतुर्थी तदर्थार्थविरहितसूत्रक्षितैः इत्यत्र प्रायः इति स्मरामि। समीचीनं कथयति तच्छब्देन विकृतिः परामृश्यते एवं खलु नाम तस्मै इदं तदर्थम् इत्यत्र तदर्थम् इत्यत्र तच्छब्दः यः वर्तते तेन तच्छब्देन विकृतेः परामर्शः क्रियते विकृत्यर्थः एतेन लब्धो भवति इति सप्तम्यर्थे प्रथमा एवं खलु तत्र तदर्थम् इत्यत्र सप्तम्यर्थे प्रथमा वर्तते इत्यर्थः तत्र एवं रीत्या विभक्त्यर्थे स्वीकारे किं लभ्यते कथयति विकृत्यर्थायां प्रकृताविति लभ्यते विकृत्यर्था या प्रकृतिः तस्याम् इति अर्थः लभ्यते विशेषस्तु उदाहरणे स्फुटीभविष्यति एवञ्च तत्र कथयति अग्रे एवञ्च तच्छब्देन चतुर्थ्यन्तेन विकृतिरेव प्रथमं निर्दिश्यते नाम चतुर्थ्यन्तं यत् पदं शोष्यते विग्रहे तेन चतुर्थ्यन्तेन तच्छब्देन विकृतेः एव प्रथमतया निर्देशः क्रियते अग्रे कथयति तथा च चतुर्थ्यन्तात् विकृतिवाचकात् इति लभ्यते चतुर्थ्यन्तं यद् विकृतिवाचकं तस्मात् तत्र नाम तस्मात् प्रत्ययः भविष्यति इति अर्थः लभ्यते तदाह विकृतिवाचकादित्यादिना नाम मूलसूत्रार्थं पश्यन्तु विकृतिवाचकात् चतुर्थ्यन्तात् तदर्थायां प्रकृतौ एवं खलु प्रकृतेः एव विकृतिः खलु जायते तर्हि विकृतिवाचकः यः शब्दः चतुर्थ्यन्तः तस्मात् विकृतिवाचकात् चतुर्थ्यन्तात् तदर्थायां प्रकृतौ नाम तन्निमित्तं या प्रकृतिः तदर्थायां प्रकृतौ वाच्यायां प्रत्ययः स्यात् प्रत्ययो भवति इति समीचीनम् तत्र उदाह्रियते उदाहरणं पश्यामः उदाहरणे एकवारम् उदाहरणं दृष्ट्वा पुनः सूत्रार्थस्य तत्र सङ्गतिः यदि क्रियते इतोपि सूत्रार्थः सुस्पष्टः स्यात् अग्रे व्याख्यातादौ किं कथयति तत् पश्यामः प्रत्ययः स्यात् यथा विहितमिति शेषः एतावत्पर्यन्तं छयद्विधिप्रकरणे अस्मिन् छप्रत्ययः येभ्यः यत्प्रत्ययश्च येभ्यः तादृशं प्रातिपदिकं यदि अत्र वर्तते विकृतिवाचकं तस्मात् यथाविहितं प्रत्ययः भविष्यति इति भावः अग्रे कथयति अङ्गारेभ्य एतानीति मूले पश्यन्तु अङ्गारेभ्यः एतानि अङ्गारीयाणि काष्ठानि इति एवं खलु एतानि अङ्गारेभ्यः वर्तन्ते तर्हि अत्र पश्यन्तु विकृतिवाचकः शब्दः कः इति अङ्गार इति तच्चतुर्थ्यन्तः खलु श्रूयते अङ्गारेभ्यः एवं खलु प्रायः तादर्थ्यचतुर्थी अत्र एवं खलु अङ्गारेभ्यः एतानि अङ्गारीयाणि काष्ठानि अपि च विकृतिः का काष्ठानि उच्यते खलु सूत्रार्थं पश्यन्तु विकृतिवाचकात् नैव काष्ठानि प्रकृतिः अस्ति क्षन्तव्यः काष्ठानि प्रकृतिः अस्ति विकृतिः का अङ्गाराणि एवं खलु तर्हि अङ्गार इत्यस्मात् शब्दात्
अङ्गार इति विकृतिवाचकः वर्तते, तस्मात् चतुर्थ्यन्तात् तदर्थायां प्रकृतौ एवं खलु। तदर्था या प्रकृतिः वर्तते, का अङ्गार इत्येव प्रकृतिः वर्तते वा न वा? नाम तदर्थायां प्रकृतिः, तस्मै अर्थः तदर्थम् इति खलु पठितं, नैव तस्मै इदं तदर्थम् इति किल। अतः तदर्थायां प्रकृतौ वाच्यायां, नाम तन्निमित्तं या प्रकृतिः अत्र अस्माभिः वक्तव्या वर्तते, विकृतिः या वर्तते, विकृत्यर्थं या प्रकृतिः अत्र, प्रकृतिः नाम अत्र शब्दरूपा प्रकृतिः न, अतः तत्र भ्रमः न प्राप्तव्यः। प्रकृतिः द्विविधा इति व्याकरणशास्त्रे वदामः खलु, धातुरूपा प्रातिपदिकरूपा च। प्रकृते तु प्रकृतिः नाम विकृतिरूपं यस्याः सकाशात् लब्धं वर्तते। तर्हि काष्ठानि प्रकृतिभूतानि भवन्ति, विकृतिः अङ्गारकं। यतः काष्ठानां यदा ज्वालनं क्रियते तदनन्तरम् अङ्गारकाणि लभ्यन्ते खलु, सः भावः। तर्हि तदेव विकृतिवाचकात्, विकृतिवाचकम् अङ्गार इति प्रातिपदिकं चतुर्थ्यन्तं। तदर्थायां प्रकृतिवाच्यायां तदा यदा, अर्थात् यदा तत्र विकृतिवाचकात् प्रत्ययः यदा करिष्यते ततः अर्थः कः अवगतः भविष्यति इत्यस्ति प्रश्नः। काष्ठार्थः नाम प्रकृतेः अर्थः अवगतः भविष्यति, प्रकृतेः विशेषणमिदं सम्पन्नं भविष्यति, अङ्गारीयाणि इति पदं। समीचीनम्। अतः अङ्गार इति चतुर्थ्यन्तात् छप्रत्ययः औत्सर्गिकः, तदर्थं विकृतेः प्रकृतौ इत्यनेन। अङ्गार छ स्थाने इयादेशः, अङ्गार इय, ततः रेफोत्तरवर्ती यः अकारः तस्य लोपः भवति, अङ्गार इय अङ्गारीय। काष्ठानि इति नपुंसकलिङ्गे बहुवचनं च वर्तते, बहुवचनं वर्तते, अतः अङ्गारीयाणि इत्यपि ज्ञानानि इतिवत् पदं सेत्स्यति विभक्तिकार्यं कृत्वा। समीचीनम्। आदिवृद्धेः स्तोत्र प्रसङ्गः नास्ति, छप्रत्यये तत्र वृद्धिनिमित्तकत्वाभावात्। समीचीनम्। कथयति अग्रे पश्यन्तु। अर्थेन नित्यसमासविधानात् अश्वपदविग्रहः इति। अङ्गारेभ्यः एतानि, एवं खलु, एवं रीत्या अश्वपदविग्रहः अत्र उच्यते। कुतः? यतोहि अर्थेन नित्यसमासः विशेष्यलिङ्गता च इति वक्तव्यम् इति अस्माभिः पूर्वं पठितं वर्तते। सम्यक्। अतः स्वपदविग्रहः अत्र नोच्यते, अश्वपदविग्रहः उच्यते। तदर्थम् इत्यत्रापि विग्रहे लौकिकविग्रहे अपि इति, अङ्गारेभ्यः एतानि इति। समीचीनम्। अग्रे कथयति, अत्र काष्ठानि प्रकृतिद्रव्याणि, तदेव यः विषयः एतावता अस्माभिः अवगतः, तं विषयं व्याख्याता कथं कथयन्नस्ति तदपि पश्यामः। अत्र काष्ठानि प्रकृतिद्रव्याणि नाम प्रकृतिद्रव्यभूतानि अत्र काष्ठानि भवन्ति। अङ्गाराः विकृतयः, अङ्गारशब्दः पुल्लिङ्गे, मया पूर्वं नपुंसके व्यवहृतः, प्रमादः मम, अतः तत् परिष्कुर्मः। अङ्गाराः विकृतयः, कदाचित् नपुंसकलिङ्गे अपि अस्ति वा न वा एतदर्थं कोशः द्रष्टव्यः। सद्यः व्याख्यातुः वाक्यं पुरस्कृत्य तु अङ्गारशब्दः पुल्लिङ्गे दृश्यते। समीचीनम्। अङ्गाराः विकृतयः, एवं खलु। कथयति, तद्वाचकात् अङ्गारशब्दात् छप्रत्यये अङ्गारीयाणि इति रूपं, तच्च साधितमपि अस्माभिः। उदाहरणद्वयम् इतोपि अग्रे वर्तते। प्राकारीया इष्टकाः शङ्कव्यं दारु, तत्रादौ
तत्र आदौ प्राकारीया इष्टकाः इति साधयामः। तत्र उच्यते प्राकारेभ्यः इमाः इति विग्रहः। अत्र पश्यन्तु, अश्वपदविग्रहः एव वर्तते। कोऽर्थः? प्राकारार्थाः इत्यर्थः। सम्यक्। तर्हि विकृतिवाचकः शब्दः कः? प्राकारः। तस्मात् प्रत्यये विहिते कः अर्थः अस्माकम् अपेक्षितः इति चेत् तत्र इष्टकार्थः तत्र अपेक्षितः। यथा प्रकृतिभूताः इष्टकाः वर्तन्ते। इष्टका अर्थात् तत्र हिन्दीभाषायाम् ईंट् इति वदामः। वन् टैप् आफ् द रा मेटीरियल् आफ् बिल्डिङ्ग् इति आङ्ग्लेन अवगन्तुं शक्नुमः। परन्तु तावती अपेक्षा नास्ति। भवन्तः एतादृशेषु विशिष्टेषु शब्देषु तत्र कोशम् उद्घाट्य पश्यन्ति चेत् तर्हि निश्चयेन तच्छब्दस्य अर्थः स्फुटः भवत्येव। भवतु। तर्हि तत्र प्रकार इति प्रकार इति विकृतिवाचकः, क्षन्तव्यः, प्राकार इति विकृतिवाचकात् छप् प्रत्ययो भवति। इ आदेशः प्राकार ईय भत्वात् लोपः कृतः मया। बहुवचने इष्टकशब्दः स्त्रीलिङ्गे बहुवचने इति कृत्वा प्राकारीयाः इष्टकाः इति प्राकारीयाः इति रूपं सिद्ध्यति। अग्रे तत्र उदाहरणं प्रदत्तम् अस्ति। भवन्तः पश्यन्ति चेत् आम्, तत्र वर्तते शङ्कव्यं दारु। शङ्कवे हितम् इत्यस्मिन् अर्थे अपि शङ्कव्यं दारु इति साधितम् अस्माभिः पूर्वम्। उगवादिभ्यो यत् इत्यनेन। प्रकृते तु शङ्कवे इदम् इति उच्यते विग्रहः, अश्वपदविग्रहः। शङ्क्वर्थमित्यर्थः। कथयति? उगवादिभ्यो यत् इति यत्। उगवादिभ्यो यत् इत्यनेन यत् इति प्रत्ययः भवति। अर्थः भिन्नः अस्ति। तदर्थं विकृतेः प्रकृतौ इत्यर्थः वर्तते। प्रत्ययस्तु उगवादिभ्यो यत् इत्यनेन एव इति। समीचीनम्। इति एतावदुक्त्वा एवम् एतत् सूत्रगतं विशेषं समापिपत् कः ग्रन्थकारः? समापितवान् इति अर्थः। लुङः प्रयोगः णन्तः कृतः मया। समापिपत्। अस्तु। इदानीम् अग्रिमं सूत्रं तर्हि वयं प्रविशामः, पश्यामः। सूत्रं भवति एवं। छदिरुपधिबलेर्ढञ् इति। तत्र सूत्रे पदच्छेदं पदपरिचयम् आदौ प्राप्नुमः। छदिरुपधिबलेः इति पञ्चम्यन्तं पञ्चमीविभक्तेः एकवचनान्तं रूपं भवति। ढञ् ढञ् इति प्रथमान्तं रूपं भवति। तत्र विग्रहः कर्तव्यः। छदिस् च षत्वं यदि कुर्मः, मूलतः सकारः एव अत्र भवति शब्दे। पश्चात् षत्वविधानानन्तरं छदिष् इत्यपि लभ्यते। छदिस् च उपधिश्च बलिश्च। छदिरुपधिबलिः। तस्मात् छदिरुपधिबलेः समाहारद्वन्द्वः अत्र भवति। कथं समाहारद्वन्द्वश्चेत्? नपुंसकलिङ्गे एकवचनमेव तत्र स्यात् खलु, वा न वा? तत्र कथयति व्याख्याता। पश्यन्तु। छदिष्
उपधि बलि येषां समाहारद्वन्द्वे सौत्रं पुंस्त्वं। नाम समाहारद्वन्द्वे अत्र समाहारद्वन्द्वे सत्यपि अत्र पुल्लिङ्गं दृश्यमानं वर्तते चेत् तत् सौत्रत्वात् समाधेयं। यथा ऊकालोऽध्रस्वदीर्घप्लुतः इति खलु पठितं। ह्रस्वदीर्घप्लुतः तत्र यथा तद्वदत्र। यद्यपि तत्र एकवचनम् आर्षम्, एवं खलु। समाहारद्वन्द्वः यदि तर्हि पुंस्त्वमपि तत्र आर्षम्। सम्यक्। इतरे त्रयोगद्वन्द्वः यदि तर्हि तत्र एकवचनम् आर्षम्। अत्र तु समाहारद्वन्द्वे सति पुंस्त्वम् आर्षम्, अन्यथा सनपुंसकम् इति पाणिनेः स्वस्य एव नियमानुसारम् अत्र नपुंसकत्वं स्यात्, परन्तु सौत्रत्वात् साधुत्वम् अत्र उच्यते। छन्दोवत् सूत्राणि भवन्ति इति कृत्वा एतादृशस्थलेष्वपि साधुत्वमेव वेदवत् स्वीक्रियते। समीचीनं। सूत्रार्थः उच्यते येभ्यः तादर्थ्यचतुर्थ्यन्तेभ्यः। खलु, नाम तादर्थ्यचतुर्थी भवति, तादर्थे चतुर्थी वाच्या इति च अस्माभिः पूर्वं पठितमेव, भवन्तः स्मरेयुः। तर्हि एभ्यः केभ्यः? छदिश बलि उपधि बलि इत्येतेभ्यः। चतुर्थ्यन्तेभ्यः। तत्रापि चतुर्थी कस्मिन् अर्थे इति चेत् तादर्थे। चतुर्थ्यन्तेभ्यः प्रकृतौ वाच्यायां ढञ्त्यर्थः, एवं खलु। नाम प्रकृतौ वाच्यायां ढञ् इति प्रत्ययः भवति। कथमयमर्थः लभ्यते? यतोहि तदर्थं विकृतेः प्रकृतौ इति सूत्रस्य अत्र अनुवर्तनं भवति। तस्मै हितम् इत्यस्मात् तस्मै इति च अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एतेषां च अत्र अनुवर्तनं भवति। समीचीनम्। उदाहरणानि पश्यामः। छादिशेयाणि, मूले उक्तं छादिशेयाणि तृणानि। समीचीनं। तर्हि अत्र तृणानि सन्ति प्रकृतिरूपाणि, एवं खलु। छदिः वर्तते, नपुंसकलिङ्गे भवति छदिः, छदींषि, छदींषि, एवं रीत्या रूपाणि भवन्ति। छदिः वर्तते विकृतिरूपं। तर्हि विकृतिरूपात् तादर्थ्यचतुर्थ्यन्तात् अत्र ढञ् प्रत्ययः भवति। छदिरूपधि बलेर्ढञ् इत्युक्तं खलु। ढञ् इति प्रत्ययो भवति प्रकृतौ वाच्यायाम् इति। प्रकृति तर्हि तृणानि, सा एषा प्रकृतिः अत्र वाच्या भवेत् इति भावः। समीचीनं। तर्हि अग्रे कथयति। छदिः तृणपटलः। गृहस्य उपरि भागः यः भवति, वर्षणादिभ्यः अस्मान् रक्षति। आतपशैत्यवर्षणादिभ्यः अस्मान् रक्षति। तच्छदिः तृणपटलः। तस्मै इमानि इति विग्रहः। इमानि तस्मै वर्तन्ते इति। कानि? तृणानि। अग्रे कथयति छदिरर्थानि इत्यर्थः। नाम छदिनिमित्तकानि इति भावः। कथयति ढञ् ए आदेशे षात् परत्वान्नत्वम् इति। छदिष इति शब्दात् ढञ् प्रत्ययः भवति चतुर्थ्यन्तात्। समीचीनम्। आदिवृद्धिः भवति छादिशेय। प्रथमाविभक्तेः बहुवचने ज्ञानानि इतिवत् छादिशेयानि इत्यवस्थायां तत्र अट्कुवाङ्नं व्यवायेपि इत्यनेन सूत्रेण षकारात् परतः षकारात् परत्वं नकारस्य वर्तते इति कृत्वा तस्य
नि इत्यत्र विद्यमानस्य नकारस्य णत्वं भवति। छादिशेयाणि इति रूपं च तत्र सिद्धं भवति। समीचीनम्। ततः तत्र अग्रिमम् उदाहरणं पश्यामः। बालेयास्तण्डुलाः इति। अत्र व्याख्याता कथयति बलये इमे इति विग्रहः। नाम इमे तण्डुलाः बलये वर्तन्ते, अतः एते तण्डुलाः बालेयाः वर्तन्ते। कथयति अग्रे बल्यर्थाः इत्यर्थः। तर्हि अत्र प्रकृतिः का? तण्डुलाः। विकृतिः का? बलिः। समीचीनम्। इमे ये तण्डुलाः वर्तन्ते ते तण्डुलाः बालेयाः वर्तन्ते इति भावः। तर्हि प्रकृते विकृतिवाचकात् बलि इति शब्दात् ढञ् प्रत्ययः आदिवृद्धिः इलोपः ए आदेशः आदौ कर्तव्यः। बाल एय बालेय जसि सति रामाः इतिवत् बालेयाः इति रूपं सिद्ध्यति इति भावः। सम्यक्। कथयति करोपहारयोः पुंसि बलिः इत्यमरः। अमरे नाम बलिशब्दः प्रयुक्तः। भागधेयः करो बलिः इति च एवं रीत्यापि तत्र बलिशब्दस्य अर्थान् वयम् अमरकोशे अपि द्रष्टुं शक्नुमः इति भावः। समीचीनम्। ततः अग्रे कथयति। इदानीं छदि शब्दविषये उदाहरणं दृष्टं, बलिशब्दविषये उदाहरणं दृष्टं। भवन्तः चिन्तयेयुः उपधिशब्दविषये तु चिन्ता एव न कृता, चर्चा एव न कृता। सः तु शब्दः द्वितीयः भवति। आदौ प्रथमस्य शब्दस्य विषये उक्तं, तदनन्तरं तृतीयस्य विषये उक्तं। द्वितीयस्य विषयस्य का गतिः, तस्य उदाहरणं कुतो न दत्तम् इति चेत् दीयते, अधुना दीयते। तत्र कश्चन विशेषः वर्तते, किञ्चन वार्तिकं तत्र अपेक्षितं वर्तते। तद् वार्तिकम् उपस्थाप्य तद्विषये उच्यमानं वर्तते। किं तद् इति चेत् कथयति उपधिशब्दादिति व्याख्याता कथयति। वार्तिकमिदं मूले पश्यन्तु वार्तिकस्य स्वरूपम्। उपधिशब्दात् स्वार्थे इष्यते। अर्थात् उपधि इति यः शब्दः तस्मात् शब्दात् तत्र स्वार्थे एव ढञ् प्रत्ययः इष्यते। तदर्थं विकृतेः प्रकृतौ इत्यस्मिन् अर्थे नापेक्ष्यते ढञ् प्रत्ययः। स्वार्थे नाम उपधिशब्दस्य यः अर्थः भवति तस्मिन् अर्थे एव अयं ढञ् अपि अपेक्षितः इति भावः। उपधिः नाम रथाङ्गविशेषः, रथस्य अङ्गविशेषः, चक्र इत्यादि, एवं चक्रे इत्यादि, चक्रम् इत्यादि। कथयति तत्र मूले पश्यन्तु। उपधीयते इत्युपधिः रथाङ्गं, तस्य व्युत्पत्तिं दर्शयन् अस्ति। एवं खलु। व्याख्याता कथयति अक्षदण्डाग्रे उपधीयते प्रोतं क्रियते इत्युपधिः। अक्षदण्डाग्रे अक्षः कः भवति इति अस्माभिः पूर्वं पठितं। तस्य दण्डाग्रे प्रोतं नाम पूर्णतया स्थाप्यते, अड्जस्ट् क्रियते, आङ्ग्लेन यदि वक्तव्यं स्थाप्यते, सः उपधिः भवति। अग्रे कथयति उपसर्गे घोः किति धायः किप् प्रत्ययः। धा नाम उप इति उपसर्गपूर्वकात् डुधाय धारणपोषणयोः इति धातोः किप् प्रत्ययः अत्र भवति। उप धा कि आतोलोपीडिजैत्याल्लोपः। आतोलोपीडिजैत्यनेन धा इत्यत्र यः आ तस्य लोपः भवति। उप ध इ उपधि इति रूपं सिद्धं भवति। उपधिरथाङ्गं तथा भाष्यादिति भावः। नाम भाष्ये एतादृशः अर्थः लभ्यते, अतः उच्यते। एवं खलु। तर्हि कथयति अग्रे मूले पश्यन्तु तदेव औपधेयम्। अत्र तदर्थं विकृतेः प्रकृतौ इति अर्थः नास्ति। उपधिः इति इत्यस्य अर्थः कः? रथाङ्गं, रथस्य एकम् अङ्गम्, एकः अङ्गविशेषः। तस्मिन् अर्थे एव अत्र
ढञ् प्रत्ययः भवति। उपधि ढञ्, उपधि एय, आदिवृद्धिः औपधि एय, इलोपः औपध एय, औपधेय सु अं पूर्वरूपं च विधाय औपधेयम् इति रूपं भवति सिद्धम् इति एतावान् विशेषः अस्मिन् वार्तिके अस्मिन् सूत्रे च वर्तते। सम्यक्। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते, अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु छयद्विधिप्रकरणस्यास्य चतुर्थः पाठः अस्माकं क्रमेण सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं सूत्रमादाय पुनः उपस्थिताः भवामः। नमः सर्वेभ्यः श्रोतृभ्यः।